शांति। तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। सिद्धिर्भवतु मे सदा। नमो नमः। गतकक्षायाम् अस्माभिः त्वा प्रत्यय लेबन्त प्रत्यय विषये अस्माभिः पठितम्। तस्य विषये तुमुन् प्रत्यय विषये सूत्रं तु पूर्वमेव दृष्टमासीत्। अधुना कानिचन सूत्राणि अवशिष्टानि आसन्। नाम अ, अस्य प्रत्ययस्य त्वा प्रत्ययस्य तथा लेप् प्रत्ययस्य तस्मिन् विषये सूत्राणि साक्षात् यदा पठनीयानि भवन्ति तदा कञ्चित् क्लेशाय भवन्तः यदि रूपाणि स्मरन्ति चेदपि साधु, यदि एतत् ज्ञातव्यं चेत् तस्य कृते प्रक्रिया आवश्यकी भवति। किन्तु अहं किञ्चित् किञ्चित् प्रतिपादयामि। यथा ज्ञायते चेत् उचितमेव, न ज्ञायते चेत् स्वतन्त्रतया कृदन्तप्रकरणविषये विस्तृततया यदा वयं प्रक्रियाम् अधिकृत्य पठामः तदा पुनः बोधयिष्यामि। स्लैड् दृश्यते खलु? सूत्रमस्ति धातोः इति अष्टाध्यायी मध्ये तृतीयाध्याये प्रथमपादे एकनवतितमम् इदं सूत्रमस्ति। सूत्रं वदति आतृतीय अध्याय समाप्तेः ये प्रत्ययाः ते परे स्युः। नाम अस्मिन् अधिकारे धातोः इत्यस्मात् सूत्रात् तृतीय अध्याय समाप्ति पर्यन्तं यानि यानि सूत्राणि आगच्छन्ति अथवा ये ये प्रत्ययाः तत्र प्रतिपादिताः भवन्ति ते प्रत्ययाः धातोः भवेयुः इति अर्थः। नाम धातोः अनन्तरम् एते प्रत्ययाः भवन्ति इति अर्थः। तेषां कृत् संज्ञा भवति इति अर्थः। केषां? ये प्रत्ययाः अस्मिन् अधिकारे भवन्ति, अस्मिन् तृतीय अध्यायात् आरभ्य अध्याय समाप्ति पर्यन्तं ये ये प्रत्ययाः बोधिताः भवन्ति तेषां नामानि कृदन्त प्रत्ययाः इति भवति। ते कीदृशाः भवेयुः? कृत् अतिङ् तिङ् इत्यस्य अर्थः भवति तिङन्त प्रत्ययाः। किन्तु इमे प्रत्ययाः तिङन्ताः न स्युः। तिप्तस् झि सिप्तस्थ मिभ्वस्मस्. So actually what they want to say from the third chapter, first pada and in 91 इति सूत्रारभ्य 91st इति सूत्रारभ्य कृदन्त प्रत्ययस्य अधिकारः आरभ्यते। तस्मिन् अध्याये ये ये प्रत्ययाः भवन्ति तेषां सर्वेषां सामान्य नामानि भवन्ति कृदन्त प्रत्ययाः इति। किन्तु ते कृदन्त प्रत्ययाः न तु सुबन्त प्रत्ययाः न तु तिङन्त प्रत्ययाः। सुभिन्नं तु अस्ति एव। इमे प्रत्ययाः क्रियापदात् भवन्ति, तिङन्त प्रत्ययाः अपि क्रियापदादेव भवन्ति। किन्तु कृदन्त प्रत्ययाः तिङ् भिन्नाः स्युः इति अर्थः। मतलब ये तिप्तस्य सिप्तस्य इसमें से कोई भी नहीं होनी चाहिए। बेसिकली दे मीन दैट। सो कृत् अतिङ् इति कृत् संज्ञाः तेषां कृदन्त संज्ञा भविष्यति। अधुना तत्र प्रथमः अस्माभिः प्रथमम् इदं सूत्रं यदि ज्ञायते चेत् वरं समानकर्तृकयोः पूर्वकाले सूत्रक्रमाङ्कः वस्तुतः इदं प्रथमम् आयाति तस्मिन् अष्टाध्यायी मध्ये, किन्तु इदं प्रथमं वयम् अवगच्छामः। समानकर्तृकयोः पूर्वकाले इति मुख्यं सूत्रं। सूत्रं किं वदति? समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः त्वा प्रत्ययः स्यात्। बेसिकली व्हाट दे आर सेइंग, यदि कर्ता समानः अस्ति, समानः एव कर्ता, यदि सः क्रियाद्वयं करोति तत्र पूर्वकाले विद्यमानात् धातोः, पूर्वकाले नाम प्रथमा क्रिया या वर्तते तत्र विद्यमानः यः धातुः वर्तते तस्मात् धातोः किं कुर्मः? त्वा प्रत्ययम् उपयुज्मः। फॉर एग्जांपल रामः भुङ्क्ते व्रजति, तत्र भुङ्क्ते इति क्रियापदम् अस्ति। क्रिया समाप्तिं जाता, पूर्णा जाता क्रिया। तत् पूर्णां क्रियां प्रदर्शयितुं त्वा प्रत्ययस्य उपयोगः क्रियते।
रेकॉर्डिंग कुर्मः खलु वयं? हाँ भवति। हाँ हाँ, चेत् भुङ्क्ते इत्यस्मात् धातोः तत्र भुज् इति धातु वर्तते। भुज् धातोः त्वा प्रत्ययस्य उपयोगः क्रियते। जकारस्य पुनः ककारः भवति। कुः इत्यादि सूत्रेण इत्यादि सूत्रेण तेन भुक्त्वा इति रूपं भवति। रामः भुक्त्वा व्रजति इति रूपं सम्पद्यते। सूत्रस्य अर्थः कः? एकः एव कर्ता भवेत्। सः क्रियाद्वयं वा अधिकाः क्रियाः कुर्युः कुर्यात्। याः याः क्रियाः समाप्तिं गताः तैः तैः धातुभिः सह त्वाप्रत्ययः उपयुज्यते। तो पहली वाली जो भी क्रियाएं समाप्त हुई, उन क्रियाओं का जो मूल रूप है, मेन रूप है, धातु है, उनके साथ त्वा प्रत्यय यूज होगा। तो सिमिलरली भुक्त्वा व्रजति, पीत्वा व्रजति। Having eaten, he goes. Having spoken, drank, right? Having drank, ऐसा बनेगा ना? Drunk. Drunk, having drunk. After drinking, he goes. Let's make simple. Okay. Then we'll see this one, 18th one to 18th. This is again निषेधात्मकम् एकं सूत्रं वर्तते। तत्र किद्वद्भावः यदा वयं त्वा प्रत्ययं कुर्मः, त्वा प्रत्ययकरणात् परं यदि धातु सेट् वर्तते, सेट् नाम नेट् सेट् इत्यादिकम् अत्र वर्तते। सेट् नाम इटा सहितः, इडागमः सहितः, इडागम सहितः इति वदामः। केचन धातवः तत्र इडागमः भवति, यथा पठ धातु वर्तते। पठ धातोः त्वा प्रत्ययान्तं रूपं साधयितुं सः धातुः सेट् अस्ति इति कृत्वा मध्ये एव इकारः उपयुज्यते। यथा पठ इ त्वा, पठित्वा इति रूपं भवति। अनेन सूत्रेण किम् उच्यते? न त्वा सेट्, सेट् धातु यः वर्तते तत्र त्वा कित् भावः तत्र न भवति। नाम इडागम सहितः यः त्वा येन धातुना सह त्वा प्रत्ययः क्रियते, तदा यद्यपि त्वा इत्यत्र तकारस्य इत् संज्ञा वर्तते, इत् संज्ञायाः फलं किं? सः यत् यत् कित् भवति, नाम यस्य कस्यापि ककारस्य इत् संज्ञा अस्ति तस्य फलं किमपि भवति। फलं किं? यदि कुत्रचित् कित् प्रत्ययः भवति तस्य आदिवर्णः वृद्धिं प्राप्नोति। वर्णस्य वृद्धिर्भवति इति कृत्वा अत्रापि शी इति धातुः अस्ति। शी धातोः इडागम सहित त्वा प्रत्ययः कृतः। शी प्लस इत्वा इति वर्तते। अधुना त्वा प्रत्ययस्य ककारस्य अयं यः ककारः वर्तते, अत्र ककारः दृश्यते खलु, क प्लस त्वा, तस्य इत् संज्ञा अस्ति लशक्वतद्धिते इत्यनेन। तस्य इत् संज्ञा अस्ति इति कृत्वा सः किम् उच्यते? कित् उच्यते। अयं त्वा प्रत्ययः कित् उच्यते। कित्व अथवा ककार इत् भवति, तस्य फलं किम्? आदिवर्णः यः तस्य वृद्धिः। नाम शी इत्यत्र धातु अस्मिन् धातौ दीर्घ इकारः वर्तते, तस्य दीर्घ इकारस्य वृद्धिः किम्? वृद्धिः भवति ऐ। तो शै इति प्राप्नोति। तत् वृद्धिं यदि प्राप्नोति, सा वृद्धि यदि प्राप्नोति, तदा अनिष्टं रूपं निर्मीयते। तद् अनिष्टं रूपम् अस्माभिः न इष्यते इति कृत्वा पाणिनिवर्याः सूत्रं लिखितवन्तः। न क्त्वा से, नाम यदा इडागम सहितः क्त्वा प्रत्ययं कुर्मः, तत्र यद्यपि कित् अस्ति किन्तु सः कित् न स्यात्। तस्य यद्यपि ककारस्य इत् संज्ञा अस्ति किन्तु तत्र सः धर्मः एव नापद्येत इति अर्थः। अधुना कित् न भवति, तदा किं भवति? गुणः भवति। शी इत्यस्य गुणः भवति। इकारस्य गुणः किम्? एकारः, न तो अविकारः। तो एकार करने के बाद क्या हो जाएगा? यू कैन राइट, लेट मी राइट इफ या where I will write. So there was a she
ओके, देन देर वॉज अ ईट, इतवा आई विल राइट, ऐसा था, इतवा था। ठीक है, अभी क्या हो जाएगा, इस सूत्र के कारण, न त्वा से, इस सूत्र के कारण इस इकार का क्या हो जाएगा, गुण हो जाएगा, और इकार के जगह पे ये वाला ए आ जाएगा। तो क्या बन जाएगा, शे, शे प्लस इत्वा। अभी ये चो यवायावह आप कर देंगे, यदि किसी भी शब्द के अंत में ए आई ओ औ आता है, उसके आगे यदि कोई भी स्वर आता है, तो ए आई ओ औ विल बी रिप्लेस्ड बाय I, O, ow. So this A will be replaced by I, right? So this is how you are going to give the form, this वाला शयित्वा, ये वाला फॉर्म आपको मिलेगा। हाँ, इति अधुना तैः किम् उक्तं सूत्रे, न त्वा सेट्, यद्यपि सः कित् वर्तते, किन्तु तस्य किद्वद्भर्मः एव न भवति, अधुना अनेन निषिध्यते, किद्वद्भावः निषिध्यते। किद्वद्भावः यदि अस्ति चेत् रूपं किं भविष्यति, शायित्वा। शायित्वा रूपम हमें कभी भी नहीं दिखाई देता, दैट इज अनिष्ट रूपम। टू गेट रीड ऑफ दैट रूप वी नीड टू निग्लेक्ट दैट विद्वत भाव, दैट इज द आइडिया। तो ऐसे करके हमें इष्ट रूप, अभी इष्ट रूप नाम की पाणिनि ग्रामर बहुत बाद में आया, भाषा पहले आई है। तो भाषा में, भाषाभ्यास में पहले शायित्व ऐसा रूप वगैरह नहीं मिलता। तो पाणिनि जी को क्या सिद्ध करना है, शयित्वा ये वाला रूप सिद्ध करना है। तो शयित्वा रूप सिद्ध करने के लिए यद्यपि तत्र कित्वत भाव था, लेकिन पाणिनि बोलते हैं कि अभी उसका किद्वत भाव मत करो। यदि किद्वत भाव करते हैं तो वृद्धि हो जाएगी, वृद्धि होती है तो ऐसा अनिष्ट रूप मिलता है जो हमें नहीं चाहिए। ओके, तो शायित्वा रूप का निवारण करके अभी क्या किया उन्होंने, शयित्वा गुण करके सर्वधातु कार्धधातुकयोः इत्यनेन सूत्रेण गुणः इत्यादिकं कृत्वा शयित्वा इति रूपं निर्मीयते। पुनः अत्र सूत्रे सेट् नाम इडागम सहित एव धातु भवेत् इति इति उच्यते। यदि इडागम सहित नास्ति चेत् किम् उच्यते, सेट् किम्, यदि सेट् धातुः सेट् एव भवेत् इति किमर्थम् उच्यते, कृ इति सेट् धातुः नास्ति। सेट् धातु नास्ति, पुनः त्वा प्रत्ययः क्रियते, त्वा प्रत्ययस्य पुनः किद्वद्भावः भवति, तेन पुनः आदिवर्णस्य वृद्धिर्प्राप्नोति, तद्वृद्धिं वारयितुं पुनः अत्र सेट् इति उक्तं। सेट् धातु यदि अस्ति तदेव तत्र किद्वद्भावः न, अन्यत्र तु कृत्वा इति रूपं भवति। एतदेकं। पुनः अग्रे रलो विपधाधलादेशंश्च इति अग्रिममेकं सूत्रं वर्तते। सूत्रं वदति, इवर्णः उवर्णः उपधा धातुः, यदि कश्चन धातुः वर्तते तस्य उपधा, मया पूर्वमेव एकः नियमः उक्तः, उपधा इत्यस्य उपान्त्यस्वरः। उप नाम यथा किं धातुम् अत्रैव स्वीकुर्मः, लिख इति धातु वर्तते, लिख, तत्र लिख इत्यत्र खकारः हलन्त वर्तते, खकारात् प्राक् कः स्वरः वर्तते, रस्व इकारः। रस्व इकारः वा रसो उकारः उपदा हल धातु यदि वर्तते, ततः अनन्तरं रलन्तात् परौ त्वा सनौ सेतौ वा हितौ स्तः। तो बोलते फिर से, अभी इनका किद्वत भाव वो कर रहे हैं, वो बोल रहे हैं यदि ई वर्ण जिनके उपधा में है, वो वर्ण जिनके उपधा में है, ऐसे जो धातु उनके आगे यदि त्वा प्रत्यय आता है, तो वो तो क्या बनेंगे, किद्वत बनेंगे, विकल्प से बनेंगे। वो विकल्प है ना, किद्वत भाव भवति नाम ये तो अभी लिखा नहीं हुआ। ओके, समवेयर आई नीड टू स्प्लिट द स्क्रीन।
तानि सूत्राणि कदाचित् अवगन्तुं क्लेशः स्यात्, किन्तु अधुना किं कुर्मः? सूत्रानुगुणं गच्छामश्चेत् क्लेशाय तु भवति एव। ओके। इति सूत्रार्थः अत्र अस्ति एव। अत्र डैरेक्ट्लि लिखधातुं स्वीकरोमि। तेषां कंडीशन का वर्तते? कंडीशन अस्ति तत्र इकारः इकारान्तः धातुः भवेत्। अरे नाम एकदा उपधा भवेत्। उपधा इत्यस्य अर्थः कः? सेकेंड लास्ट। लिख इत्यत्र सेकेंड लास्ट किम् अस्ति? ल अस्ति, इ अस्ति, ख अस्ति। सेकेंड लास्ट कः वर्तते? इकारः वर्तते। हाँ। तद्वद् धातुः वर्तते। तद्वद् धातोः यदि त्वा प्रत्ययः क्रियते, प्रत्ययद्वयम् अत्र उक्तं वस्तुतः, किन्तु अत्र त्वा प्रत्ययस्य प्रकरणं प्रचलति इति कृत्वा त्वा प्रत्ययं स्वीकृत्य वयं नियमं अत्र पश्यामः। यदि इकार ह्रस्व इकार उपधक् कश्चन धातुः वर्तते, ततः त्वा प्रत्ययः क्रियते, त्वा प्रत्यय मध्ये वस्तुतः त्वा इति रूपं वर्तते खलु। अस्य ककारस्य इत् संज्ञा अस्ति। ओके, इत् संज्ञा अस्ति। इत् संज्ञा नाम तस्य इकार तस्य ककारस्य इत् संज्ञा भूत्वा तस्य लोपः भवति, अवशिष्यते त्वा। यस्य यस्य ककारस्य इत् संज्ञा भवति तस्य अपि फलं वर्तते किमपि। फलम् अस्ति इति किति च इति एकं सूत्रं वर्तते। तेन किति च इति सूत्रेण आदि यः वर्णः तस्य किं भवति? वृद्धिः प्राप्नोति इति अर्थः भवति। अधुना तद्वृद्धिं करणात् प्राक् सूत्रार्थम् अवगच्छामः। ए वर्णः उवर्ण, ई वर्ण उवर्ण उपदा हलादेः अयं धातुः कीदृशः वर्तते? हलादि वर्तते। अत्र उ लिखामि विकल्पेन। नाम ई वर्ण उवर्ण उपधा यस्य वर्तते, पुनः हलादि धातु वर्तते। हलादि नाम व्यञ्जनादि धातु भवेत्। अयं धातु लिख धातु व्यञ्जनादि अपि अस्ति, पुनः इकारः उपधा संज्ञक अपि अस्ति। ततः रलन्तात् यदि कश्चन रलन्त धातु नाम रल मध्ये रल प्रत्याहारे ये ये वर्ण आगच्छन्ति तद् अन्ते यस्य वर्तते तादृशः अपि धातुः। ततः परौ यदि त्वा प्लस सन् प्रत्ययः आयाति सः सेट् धातुः भवेत् पुनः। ततः किद्वद्भावः विकल्पेन भवति। फलं किम्? कित् किद्वद् किद्वद्भावः विकल्पेन वा इति वदामि। विकल्पेन नाम किम्? अधुना पक्षद्वयं लिखामि। किद्वद्भाव पक्षे तथा द्वितीयं लिखामि किद्वद् अभाव पक्षे। ओके, रूपद्वयं निर्मीयते। अधुना किं? पुनः एतत् सर्वं लिखामः। यत्र किद्वद्भावः वर्तते तत्र अरे किं प्रचलति इदम्? ओके, नहीं। ओके, अत्र लिखामि एव। किद्वद्भावः यदा भवति तदा अयं यः लकार उत्तर इकारः, तत्रापि लिखामि ल प्लस इ। ओके, लकार उत्तर यः इकारः तस्य इकारस्य किं भवति? वृद्धिः भवति। किद्वत् पक्षे वृद्धिः भवति। वृद्धि कृता ऐ इति रूपं तत्र आगतं। मेलयित्वा किं भविष्यति? लेखित्वा। इदमपि रूपं साधु। यदा किद्वद्भावः न करणीयः तस्मिन् पक्षे किं भवति? एकं सूत्रम् आयाति सार्वधातुक अर्धधातुकयोः गुणः। तेन लि इत्यत्र विद्यमानः यः इ तत्र किं भवति?
तत्र गुणः भवति। लकारस्य इकारस्य गुणः कः? अस्य गुणः भविष्यति एकारः। नाम यदि एकारं लिखामः न अत्र गुणः अपि न करणीयं, यथा अस्ति तथैव स्थापनीयं। मध्ये एव खकारः आगतः खलु। सर्वं वाह अच्छा। उगन्तलघुपदस्य च प्राप्ति किति च किति अनेन गुणवृद्धिर् निषिध्यते। ओके, तो अपरस्मिन् पक्षे गुणवृद्धिर्किमपि न भविष्यति, तत्र रूपं भविष्यति लिखित्वा। तो हमने अभी तक जो भी पढ़ा है तो लिखित्वा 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 ऐसा वाला रूप हम यूज करते हैं, लेकिन लेखित्वा यदि कोई लिखता है वो भी गलत नहीं है। तो ये दो दो रूप इससे मिले। सो दिस इज हाउ द सूत्रास आर गोइंग। ओके, लास्ट वन आई विल इंट्रोड्यूस। जी बोलो। So what is set dhatu means? Sa it अ, set. अ, केचन धातवः सन्ति, ते धातवः इडागमसहिताः, तत्र इडागमः भवति, यथा पठ धातु, लिख धातु, इडागम उनके बीच में होता है, तो आप प्रत्यय वगैरह यूज करने के पहले। जी जी मीरा जी, यू वांट टू आस्क समथिंग? जी, नो क्वेश्चंस राइट? ओके, Meeraji, you're mute. We can't hear. Okay, that il plus I, right? Il plus I plus kitva, right? You made it likhitva instead of laikitva. no no no, okay okay, which one you are saying about? You wrote in the Word document Mm-hmm. Why it is not coming? il plus I, right? Vriddhi became vriddhi. And il plus I, how did it become le? Mm-hmm. Okay, again भावः भवति in set. Let me go towards sutra again. Just a minute, huh? And no problem, we can cover it next time. Don't worry about it. No, we have to cover right now. Okay, so sutra says, after the verb which begins in the consonant and the ends in the letter R and has its penalty E, rasva, U or dirgha E, U or U, the twa and san affix are optionally kept. The wording of the sutra requires the little explanation. It consists the following words: run, rल प्रत्याहार विनो, विपदा, तो विपदा we also we know, we मतलब we plus e becomes we, and the haladehe we know that, sanshcha also we know. Okay, then लिखित्वा, the द्यूत to shine literally becomes लिखित्वा or लेखित्वा. The प्रक्रिया, where is प्रक्रिया? No प्रक्रिया. वेति वर्तते सेट इति च
उश्च उश्च उपरतौ भवतः विकल्पेन कित् भवतः। ओके, कित् इत्यस्य पुनः कृतिविति च इति एकं सूत्रं वर्तते, तस्य एकदा अर्थं पश्यामि, तेन क्ल्यारिटी भविष्यति। किति च किति च कित् Also, one more question. Samscha, what does samscha mean? Ralo, vyupadha, halade. Samscha, what does samscha mean? तद् प्रतिपादयामि, एतत् पूर्वं समापयामि अधुना। कित् ङित् प्रत्ययस्य उपस्थितौ इग्लक्षणं गुणकार्यं वृद्धिकार्यं च निषिध्यते। गुणवृद्धि अनेन सूत्रेण निषिध्यते। अधुना गुणवृद्धि विकल्पेन निषिध्यते इति कृत्वा एकस्मिन् पक्षे तत्र गुण न भविष्यति, वृद्धिर्न भविष्यति इति कृत्वा लिखित्वा इति रूपं भवति। यस्मिन् पक्षे गुणनिषेधः नास्ति तस्मिन् पक्षे लिख इत्यत्र लेख इति भविष्यति, लेखित्वा इति भवति, गुणः भविष्यति इति एकः अर्थः। लघुपद पुगन्तलघुपदस्य गुणः इति सूत्रेण तत्र किं भवति, यदि रस्वैकारान्त लिख धातुः उपधा संज्ञक तत्र इकारः वर्तते इति कृत्वा तस्य इकारस्य पुगन्तलघुपदस्य च इत्यनेन सूत्रेण लघुपद यः इकारः तस्य गुणः भवति। गुण इत्यादिकं कृत्वा तत्र किं रूपं भविष्यति, लेखित्वा इति रूपं भविष्यति। तत्र वृद्धिर्नास्ति, क्षम्यताम्। हाँ, अभी आपने पहला वाला सूत्र पूछा, कहाँ गया वो? या दिस वन, राइट? Yeah, we cannot see the full screen over here. Can you make it full screen? We can only see partially. ये वाला this sun is kind of sannanta forms. There are kind of pratyaya, sun pratyaya, like मुमुक्षु इत्यत्र क्रियापदात् यदि सन प्रत्ययं कुर्मः मुच धातोः चेत् मुमुर्षति, मुमुक्षति इति रूपं भवति। तथैव पठ धातोः सन प्रत्यय कुर्मश्चेत् पिपतिषति इति कश्चन एकः सन्नन्त प्रत्ययो वर्तते। लिख धातोः लिलिखिषति अथवा लिलेखिषति इति सन्नन्त फॉर्म वर्तते। एकः प्रत्ययविशेषः, तस्य विषये अपि अनन्तरं पश्यामः एव। चेत् अस्माभिः अधुना रूपद्वयं प्राप्तम्, एकं लिखित्वा इति, एकं लेखित्वा इति अपरम् इति सूत्रानुगुणं तत्र अस्ति। तथैव उदितो वा इति एकं सूत्रं वर्तते। सूत्रस्य अर्थः उदितः परस्य क्त्वा इत् विकल्पेन। तत्र पुनः विकल्पेन इडागमः भवति। कस्मात् धातोः? उदित धातोः। अधुना उदित इत्यस्य कः अर्थः इति चेत् ह्रस्व उकारः इत् यस्य वर्तते। Can you please scroll down, Avinash? We cannot see that one sutra after 5. अच्छा, ये लास्ट वाला ऐसा दिखेगा। ओके, हाँ, करते तो नहीं दिखता। सो उदितो वा नाम यदि कश्चन धातुः वर्तते, धातुपाठे धातवः यत्र भवन्ति तत्र तस्य नाम शमो इति धातु दीयते। वस्तुतः वयं यदा पठामः शम् इति एव अवशिष्यते, उकारस्य एक संज्ञा भवति, तस्य लोपः भवति। मूल धातु तत्र शमो उपशमे इति वर्तते। अधुना तस्य उकारस्य संज्ञा अस्ति इति कृत्वा तस्य नाम किम्? उदित इति तस्य नाम।
उदित उदितः धातोः परस्य त्वा प्रत्ययस्य त्वा भवेत्। हा, अत्र त्वा प्रत्ययस्य इडागमः विकल्पेन भवति। यः उकारान्त धातुः वर्तते शमु इति उकारान्तः, तत्र उकारः यदि तस्य इत् संज्ञकः अस्ति, इत् संज्ञा यदि तस्य वर्तते, उपदेशे अच् अनुनासिक इत् इत्यनेन सूत्रेण तत्र इत् संज्ञा भवति। तादृशात् उदितात् धातोः यदि त्वा प्रत्ययः भवति तदा विकल्पेन इडागमः तत्र करणीयः। नाम अधुना शम इति शमु इति धातु आसीत्, तत्र उकारस्य इत् संज्ञा सः लुप्तः, शम इति अवशिष्यते। शम धातोः इडागमः एकदा क्रियते एकदा न क्रियते। यदि इडागमः क्रियते इकारः आनीयते तदा शमि लस्त्वा शमित्वा इति एकं रूपं भवति। यत्र इडागमः नास्ति तत्र पुनः नुडागम इत्यादिकं कृत्वा धातोः दीर्घं कृत्वा शान्त्वा इति रूपं भवति। प्रक्रिया प्रदर्शयितुं नाम समयः गच्छति इति कृत्वा मया न लिखिता, किन्तु कदाचित् प्रदर्शनीया भविष्यति। यदा सर्वं प्रकरणम् एव नाम सामान्यतया ज्ञानम् एतेषां भविष्यति, तदनन्तरं प्रक्रियाम् अधिकृत्य वयं किं कुर्मः, सर्वाण्यपि सूत्राणि पठिष्यामः। तद्वदेव So udito va uditah parasya. So there is no u in sham. No, it is not appearing, but main root, if you see the Panini Sutra Pata, it would be like this: Shamu Upashame. So that Sham is preceded, followed by U. That Ukara gets its संज्ञा by Upadeshe Ach Anunasikah it. उपदेशस्य अन्ते नाम धातोः अन्ते यदि कश्चन स्वरः आयाति, अन्त्यं उपदेशे किम् उपदेशे अच्, यः अच् वर्तते, अच् नाम स्वरः वर्तते, तस्य इत् संज्ञा भवति। इत् संज्ञायाः फलं किं, तस्य लोपः भविष्यति, अवशिष्यते किं शम्। ततः विकल्पेन इडागमः क्रियते, पुनः त्वा प्रत्ययः चेत् रूपं भवति शमित्वा इति एकं रूपं भवति। इडागम सहित शमित्वा इति रूपं भवति। ततः अग्रिमम् एकं सूत्रं वर्तते, जहातेश्च त्रि इति। नाम जहाति हा धातु वर्तते, हा धातोः इडागमः भवति, हित्वा इति रूपं भवति। विकल्पेन हात्वा इत्यपि रूपं भवति। हांग इति भिन्नः धातु, हा ओहांग त्यागे इति एकः धातु। नाम धातु पाठे पुनः गन्तव्यं। सर्वं सर्वम् अत्र नूतनं नूतनं एव न भासते। ल्यप् प्रत्ययस्य कृते इदम् एकं सूत्रं, समासे अनय पूर्वे क्यो ल्यप् अव्यय पूर्वपदे अनय समासे क्यो ल्यप् आदेशः स्यात्। नाम किं, पुनः लेबन्त विषये यथा नियमाः उक्ताः ते नियमाः स्मरणीयाः। एकम् इतोपि एकं सूत्रम् अस्ति, अलङ्खल्वयोः प्रतिषेधयोः प्राचां क्त्वा। प्राचाम् इति सूत्र, प्राचाम् इति पदेन पाणिनिवर्याः अत्र किं कुर्वन्ति, अत्र प्राचीनाः ये आचार्याः आसन् ते आचार्याः अलम् तथा खलु इति अनयोः शब्दयोः प्रयोगे त्वा प्रत्ययमपि कुर्वन्ति स्म। यथा प्राचां ग्रहणं पूजार्थम् इति ते अत्र वरदराजाचार्याः लिखन्ति, ते वदन्ति प्राचां ग्रहणं प्राचीनानाम् आचार्याणाम् अत्र मध्येव ग्रहणं कृतं पाणिनिवर्येण। किमर्थं कृतं, पूजार्थं। ते सर्वदा एव प्राचीन आचार्याः आदरणीयाः। So in research work also, whenever we take some reference from someone, we have to show that this is taken from that acharya, this is taken from this thesis or this letter, this paper. Similarly, Paniniji does. Paniniji says, so pracham grahanam. So according to our ancient, Vyakarana, they used to use tva pratyaya even along with khalam, sorry, not alu, alam and khalu. Etaihi sah. For example, alam dattva. Alam iti निषेधार्थक वर्तते. Alam. Alam dattva.
तो तत्र दा इति धातोः त्वा प्रत्ययः कृतः दत्वा इति रूपं त्वा प्रत्ययान्तं रूपं वर्तते केन सहितः उपयुक्तम् इति चेत् अलम् इत्यनेन सह तथैव खलु खलु इण्डीड् अनेन अस्मिन् योगे अस्य योगे अपि अथवा अनेन सह अपि त्वा प्रत्ययस्य उपयोगः कर्तुं शक्यते उदाहरणं किं पित्वा खलु इति तो अलम शब्द के साथ भी खलु शब्द के साथ भी प्राचीन आचार्यों के अनुसार त्वा प्रत्यय का यूज किया जा सकता है सो दिस इज द बेसिकल आइडिया ओके इमानि सूत्राणि त्वा तथा लेप् प्रत्यय विषय भवन्तः किं कुर्वन्तु समीचीनं किं वर्तते धातोः त्वा प्रत्यय योजितानि यानि यानि रूपाणि भवति तानि स्मर्तव्यानि ल्यबन्त प्रत्ययस्य अन्तिमं रूपं यद् भवति तत् स्मरणीयं सूत्राणि यद्यपि न स्मर्यन्ते तथापि क्लेशाय न अस्तु अधुना केचन संशयाः प्रश्नाः वा सन्ति चेत् पृच्छन्तु किमपि वक्तव्यम् अथवा प्रष्टव्यम् अस्ति वा This I've been new to Sanskritam, right? I mean, like I haven't. I'm learning through you, and here and there I learned something, but to go into all these details and all that stuff, it's all new to me. So I'm unable to comprehend it very well. जी इवन आई एम नॉट इन टच विथ ऑल द थिंग्स तो मुझे भी कुछ कुछ नया नया ही लगता है ना जनरली वी जस्ट यूज सिंपल फॉर्म्स एंड टेक्निकल ऑल द प्रक्रिया ऑल द टाइम वी डोंट फॉलो दैट्स हाउ तो जब भी हमें यूज करना है पठित्वा हम डायरेक्टली पठित्वा करते वो पठित्वा कैसे बनता है वी डोंट फॉलो ऑल द रूल्स इन द सेंस वी डोंट गो इनटू द इसलिए पठ धातु से सेट है या अनिट है इसका विचार हम करते नहीं लेकिन उन्होंने अभी प्रक्रिया में वो सारा विचार किया है जब पूरी प्रक्रिया पढ़ेंगे तब शायद अच्छी अंडरस्टैंडिंग हमारी हो जाएगी So if I go to ashtadhyayi.com, I can look at all these sutras, right? Sutras but when I search, I'm not able to find it properly. When I say, okay, twa pratyaya, like that, when I search, it doesn't show up. You are not going to get that. You have to understand this sutra belongs, this sutra is made for twa pratyaya. Then that sutra, if you know, then you can bring that sutra and you search for a meaning. That's it you can do, nothing else. Oh, I have to know the sutra number and then only I can get it. Okay. So today we will stop here. So you mean there is no separate chapter for the pratyaya in Ashtadhyayi, right? No, there are only, if you see Laghu Siddhanta Kaumudi, in Ashtadhyayi they have mixed up all the sutras in between. Somewhere comes in first chapter, second chapter, sometimes third chapter, like that. There Nisheda, etc. But in Laghu Siddhanta Kaumudi or Siddhanta Kaumudi, particularly